ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासेषु तत्पुरुषसमासप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् अर्धन्नपुंसकम् इति सूत्रस्य अर्थः दृष्टः। समांशवाच्यर्धशब्दः नित्यं क्लीबे भवति, सः प्राग्वत् नाम सः समर्थेन सुबन्तेन सह समस्यते। तत्र तत्पुरुषसमासश्च भवति। किञ्च तत्र अर्धं पिप्पल्याः इत्यत्र पिप्पल्याः इति एकविभक्तित्वात् उपसर्जनसंज्ञा न स्यात्, तदर्थं वार्तिकं पठितम्। एकविभक्तौ अषष्ठ्यन्तवचनम् इति। अतः तत्र उपसर्जनह्रस्वः नाम गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः न प्रवृत्तः इति विशेषः दृष्टः। ततः एकदेशी समासविषयकः अयम् उपसर्जनसंज्ञा निषेधः, तेन पञ्चखट्वी इत्यादि सिद्ध्यति इति भाष्य प्रामाण्यं पुरस्कृत्य अयं सिद्धान्तः उच्यते। तत्र भाष्ये इत्थम् उक्तं वर्तते। ततः अर्धं पिप्पल्याः अर्धपिप्पली इति रूपं साधितं। क्लीबः यदा तु न भवति अयम् अर्थशब्दः तदा तु ग्रामार्थः इत्येव भवति। ग्रामस्य अर्थः ग्रामार्थः इति षष्ठी इत्यनेन एव समासः भवति। किञ्च द्रव्यैक्ये एव भवति। अर्धं पिप्पलीनाम् इति अनेकाधिकरणे सति न भवति। तदनन्तरं द्वितीयतृतीयचतुर्थतुर्याण्यन्यतरस्याम् इति अग्रिमं सूत्रमस्माभिः पठितम्। तत्रोक्तम् एतानि एकदेशिनां सह प्राग्वत् इति नाम तत्पुरुषसमासः भवति। द्वितीयं भिक्षायाः द्वितीयभिक्षा, तृतीयभिक्षा, चतुर्थभिक्षा, तुर्यभिक्षा इत्यादीनि उदाहरणानि तत्र साधितानि। अत्र एकदेशिना इति न उच्येत यदि, तर्हि द्वितीयं भिक्षायाः भिक्षुकस्य इत्यत्रापि अनिष्टः समासः स्यात्। अतः एकदेशिना इति अत्र अनुवर्तते एव। ततः तत्र अग्रे अन्यतरस्यां ग्रहणसामर्थ्यात् पूर्णगुण इति निषेधं बाधित्वा पक्षे षष्ठीसमासोऽपि भवति। भिक्षा द्वितीयम् इत्यपि उदाहरणं भवति इति तत्र अस्माभिः दृष्टम्। ततः अनन्तरं प्राप्तापन्ने च द्वितीयया इति अग्रिमं सूत्रम् अस्माभिः पठितं। प्राप्त आपन्न इति शब्दः द्वितीयान्तेन सह समस्यते, तत्पुरुषश्च समासः भवति। पक्षे द्वितीयाश्रितातीति इति द्वितीया तत्पुरुषसमासः अपि अत्र भवति। प्राप्तः जीविकां, प्राप्तजीविकः जीविका प्राप्तः उभयतः अपि भवति। आपन्नजीविकाः आपन्नजीविकः आपन्नजीविकापन्नः इत्यपि भवति। तत्र आपन्नजीविकाः इति पाठः सम्यक् कर्तव्यः। आपन्नजीविकः इत्येव वक्तव्यम्। स्त्रीलिङ्गे अपि प्रयोगसाधनाय तत्र युक्तयः दर्शिताः। यत् इह सूत्रे द्वितीयया अ इति छित्त्वा अकारोऽपि विधीयते, तेन जीविकां प्राप्ता स्त्री प्राप्तजीविका आपन्नजीविका इति इमानि उदाहरणानि अपि भवन्ति इत्युक्तम्। ततः कालाः परिमाणिना इति सूत्रं पठितं। परिच्छेद्यवाचिना सुबन्तेन सह कालाः समस्यन्ते इति उदाहरणस्य सूत्रस्य अर्थः दृष्टः। ततः मासः जातस्य मासजातः द्व्यः जातः
द्वयोरह्नोः समाहारः द्व्यः जातस्य इति विग्रहे उत्तरपदेन परिमाणेन द्विगोः सिद्धे बहूनां तत्पुरुषस्योपसङ्ख्यानम् इति वार्तिकं पठितम्। इदं बहूनां तत्पुरुषस्य सङ्ख्यानं द्विगोः सिद्ध्यर्थम् उक्तम्, अन्यथा द्विगुसमासः न स्यात्, तथा चेत् द्व्यः जात् इति रूपं न स्यात्। द्वे अह्नि जातस्य यस्य सः द्व्यः न जातः इति तत्र उदाहरणम् अस्माभिः दृष्टम्। आम्, द्व्यः जातः इत्यत्र द्व्यः न जातः इत्यत्र च कश्चन भेदः अस्ति। नाम अत्र अह्नादेशः जातः वर्तते, तत्र उक्तम् अह्नोः न एतेभ्यः इति वक्ष्यमाणः अह्नादेशः इति। एवं खलु। पूर्वत्र तु न सङ्ख्यादेशसमाहारे इति निषेधः इति। एवं खलु। पूर्वत्र नाम तत्र द्व्यः जातः इत्यत्र तत्र समासान्तः उक्तः। एवं खलु इति पठित्वा ततः सप्तमीषौण्डैः इति प्रयोगः अग्रे अस्माभिः पठितः इति सूत्रम् अस्माभिः पठितम्। सप्तम्यन्तं शौण्डादिभिः प्राग्वद्वा इति सूत्रस्य अर्थः दृष्टः। अक्षेषु शौण्डः अक्षशौण्डः इति उदाहरणं साधितम्। अत्र गणे अधि इति शब्दः अपि पठ्यते, अतः ईश्वराधीनः इत्यादयः प्रयोगाः अपि भवन्ति। तत्र ईश्वराधि इति शब्दात् अषडक्षशितङ्कुलङ्कमालम् इत्यादि सूत्राणात् नाम अध्युत्तरपदात् इति समग्रं सूत्रं भवति। तेन सूत्रेण खप्रत्ययः भवति, ईश्वराधीनः इति प्रयोगः सिद्धः भवति। ततः तत्र अग्रिमं सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अक्षेषु शौण्ड इति शौण्डः क्रियाकुशलः वैषयिकाधिकरणत्वे सप्तमी अक्षविषयकक्रीडाकुशल इत्यर्थः। अत्रेति शौण्डादौ इत्यर्थः। ईश्वराधीन इति प्रपञ्चेति शेषः, ईश्वरे अधीति विग्रहः, अधिरीश्वरे इत्यदेः कर्मप्रवचनीयत्वं। यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इति सप्तमी। तदन्तस्य अधिनासमासः सुबुलुकु। अषडक्ष इति अध्युत्तरपदात् खः ईनादेशः ईश्वराधीन इति रूपम्। सम्यक् इति तत्र विशेषः कश्चन उक्तः। नाम एतावत्पर्यन्तश्च व्याख्यागतः भागः पठितः। सम्यक्। तत्र कालाः परिमाणिनः इत्यत्र सूत्रे उदाहरणद्वये ईषद्व्यत्यासः अस्ति, तत्र अवधानं कुर्वन्तु। द्व्यः जातः इत्यत्र द्व्यः इति वर्तते, एवं खलु। अग्रे च द्व्यः न जातः इति उदाहरणद्वयम् अस्माभिः साधितं वर्तते। द्व्यः जातः इत्यत्र राजाः सखिभ्यश्च समासान्तश्च भवति। सम्यक् इति अस्ति। अपि च अग्रे द्व्यः न जातः इत्यत्र तु द्व्यः न इति पाठः दृश्यते खलु। अत्र द्व्यः न जातः, अतः तत्र तु अह्नादेशविशेषः अस्ति। अह्नोः न एतेभ्यः अह्नादेशः तस्मिन् पक्षे भवति, अतः तद् अह्नादेशः अपि अग्रे पठिष्यते। टच् विधायकं सूत्रमपि अग्रे पठिष्यते, परन्तु रूपयोः अनयोः द्वयोः भेदः अस्ति। सः भेदः अपि जागरूकतया अस्माभिः अवगन्तव्यः। सम्यक्। एतावान् विषयः गते पाठे सम्पन्नः। अयं च सप्तमः पाठः अस्माकं क्रमे तत्पुरुषसमासस्य सम्पन्नः। अधुना तावत् तत्पुरुषसमासस्यास्य अष्टमः पाठः अस्माकं क्रमे तत्र अग्रे भवति आरब्धः। तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। सिद्धशुष्कपक्वबन्धैश्च। व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति, सिद्धशुष्का इति उक्त्वा।
सिद्धशुष्कपक्वबन्धैः इति तृतीयान्तं पदं भवति। तृतीयाविभक्तेः बहुवचनान्तं भवति। एवं खलु। च इति अव्ययपदं भवति। सिद्धश्च शुष्कश्च पक्वश्च बन्धश्च सिद्धशुष्कपक्वबन्धाः तैः सिद्धशुष्कपक्वबन्धैः। सम्यक्। च इति अव्ययं भवति इति उक्तमेव। इतरेतरयोः द्वन्द्वः च भवति प्रथमे पदे। प्रकृते तदेव सुप् सः सुपा समासः तत्पुरुषः विभाषा सप्तमी शौण्डैः इत्यतः सप्तमी इति च अनुवर्तते। व्याख्याता कथेंश्च अस्ति सप्तमीत्यनुवर्तते तदाह एतैः सप्तम्यन्तं प्राग्वतिः। एतैः कैः सिद्धादिभिः सप्तम्यन्तं नाम पूर्वपदं सप्तम्यन्तं भवति। उत्तरपदत्वेन एते सिद्धादयः सिद्धादिषु कश्चन भवति। एतेषु सिद्धादिषु कश्चन भवति उत्तरपदत्वेन। प्राग्वत् नाम तत्पुरुषसमासः भवति। किमुदाह्रियते? साङ्काश्यसिद्धः। तत्र कथं विग्रहः इति चेत् साङ्काश्ये सिद्धः, साङ्काश्यसिद्धः इति तत्र कथयति। साङ्काश्यशब्दस्य व्युत्पत्तिं कथयति। सङ्काशेन निवृत्तं साङ्काश्यम्। अत्र सङ्काशशब्दात् तत्र अण्य प्रत्ययः भवति प्रायः। मुञ्छणकठजिलसेनढिङ् भगभिङ् कखटकोरिहणकृशाश्वर्य इत्यादि दीर्घं सुदीर्घं सूत्रं तद्धितेषु पठेष्यते। तेन अण्य अथवा य प्रत्यय अण्य इत्येव भवति इति स्मरामि। साङ्काश्य इति शब्दः सिद्धः भवति। सङ्काशेन निर्वृत्तं नगरं साङ्काश्यं नाम निर्मितं नगरं। तत्र सिद्धः नाम साङ्काश्ये। तत्र नाम क्व? साङ्काश्ये सिद्धः। सिद्धः नाम उत्पन्नः अथवा ज्ञातः वा इति एतावन्तः अर्थाः भवन्ति। साङ्काश्यसिद्धः इति। साङ्काश्यनगरे सिद्धः अथवा उत्पन्नः अथवा जातः इति एतावन्तः अर्थाः वर्तन्ते साङ्काश्यसिद्ध इति शब्दस्य। समीचीनं। ततः तत्र अग्रिमं शब्दं यदि पश्यामः वयं तर्हि तत्र शुष्क इति शब्दः दृश्यते। एवं खलु। तत्र उदाहरणं यदस्ति तद् उदाहरणं प्रति इङ्गितं करोति व्याख्याता। आतपशुष्क इति एवमस्ति खलु। तत्र आतपे शुष्कः इति विग्रहः इति कथयन्नस्ति व्याख्याता। एवं किल। ततः पक्व इति अस्ति अग्रे क्तप्रत्ययान्तत्वं। पचो वः क्त इत्यस्य स्थाने व इति भवति। स्थाली पक्वः कः विग्रहः? स्थाल्यां पक्वः इति विग्रहः। चक्रबन्धः चक्रे बन्धः इति विग्रहः। षण्डादिगणे एतेषां पाठाभावात् पृथगुक्तिः। पाठाभावात् तदनन्तरं पूर्णविरामः दृश्यते, सः अपाकरणीयः। एवं खलु। पृथक्तया उक्तिः अतः उक्ता इति। ततः अग्रे अस्मिन् सूत्रे तर्हि एतावानेव विशेषः भवति। अग्रिमं सूत्रमधुना पठ्यते। सप्तमी तत्पुरुषसमासविधायकम् अग्रिमं सूत्रं भवति ध्वाङ्क्षेण क्षेपे इति। तत्र ध्वाङ्क्षेण इति तृतीयान्तं भवति। तृतीयाविभक्तेः एकवचनान्तं भवति। क्षेपे इति सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। प्रकृते सुप् सः सुपा समासः तत्पुरुषः विभाषा सप्तमी इत्येतानि पदानि अनुवृत्त्या लभ्यन्ते। ध्वाङ्क्ष इति अर्थग्रहणं कुतः? व्याख्यानात् इति कथयति। नाम ध्वाङ्क्षार्थे ध्वाङ्क्षशब्दोऽपि कदाचित् स्यात्, परन्तु ध्वाङ्क्षार्थे अन्ये ये शब्दाः सन्ति तेऽपि अत्र भवन्ति इति भावः।
क्षेपः नाम निन्दा इति वयं जानीमः। तदाह ध्वांशवाचिना सह सप्तम्यन्तं समस्यते इति मूले सूत्रार्थः उक्तः खलु। ध्वांशवाचिना अथवा ध्वांशवाचकेन शब्देन सह सप्तम्यन्तं समस्यते निन्दायां। क्षेपपदं व्याचष्टे निन्दायामिति सूत्रार्थे व्याख्यातवान् इति भावः। तीर्थे ध्वांशः इव तीर्थध्वांश इव, तीर्थध्वांश इति मूले उक्तं खलु, तीर्थे ध्वांशः इव तीर्थध्वांशः। ध्वांशः काकः, सः इव यः गुरुकुले चिरन्न तिष्ठति सः इत्यर्थः। एवं खलु, काकः एकत्र चिरन्न तिष्ठति, अन्यत्र अन्यत्र गच्छन् भवति। तादृशः छात्रः यः गुरुकुलम् आगच्छति परन्तु अध्ययने रुचिमान् न भवति, अन्येषु विषयेषु एव रुचिमान् भवति, न च तिष्ठति तत्र, सः तीर्थध्वांशः। एवं हि निन्दा भवति। अर्थग्रहणस्य प्रयोजनमाह तीर्थकाक इति। एवं खलु, तद् तीर्थे काक इव। यदा तीर्थे काकः भवति, कदाचित् आगच्छति, कदाचित् नागच्छति, कदाचित् दयते, दयनं कृत्वा अन्यत्र गच्छति। अतः प्रकृते निन्दायां गम्यमानायाम् अयं समासः भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते कृत्यैर्णे इति। कृत्यैः इति तृतीयान्तं भवति, ऋणे इति सप्तम्यन्तं भवति। कृत्यसंज्ञकाः प्रत्ययाः कृत्सु अन्तर्भवन्ति, तेषां विषये असकृच्चर्चा जाता वर्तते। इतोपि सद्यः एव इतोपि विशेषेण ज्ञेयं यदि, तर्हि कृत्याः इति अधिकारः द्रष्टव्यः सम्यक्। ततः अग्रे अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता कथयति सप्तमी इत्यनुवर्तते। एवं खलु, तदेव अन्याः अनुवृत्तयः अपि अत्र अन्तर्भवन्ति। यथा कृत्यैः नैव सः समासः तत्पुरुषः विभाषा सप्तमी, सप्तमी षौण्डैः इत्यतः सप्तमी। कृत्यग्रहणेन प्रत्ययग्रहणपरिभाषया कृत्यसंज्ञकप्रत्ययान्तग्रहणम्। एवं खलु, कृत्याः प्रत्ययाः सन्ति, तव्यतव्यदनीयरादयः। एवं खलु, ऋणे ऋणपदम् आवश्यकोपलक्षणम् इति भाष्यम्। आवश्यकस्य उपलक्षणं नाम आवश्यकार्थे ऋणशब्दः अत्र प्रयुक्तः वर्तते इति भावः। सम्यक्। तदाह सप्तम्यन्तं कृत्यप्रत्ययान्तैः सह प्रागवदावश्यकमिति मूले सूत्रार्थः द्रष्टव्यः। यद्यपि व्याख्यात्रापि समग्रः उक्त एव, तथापि वयं पश्यामः। किं कथयति, सप्तम्यन्तं कृत्यप्रत्ययान्तैः सह प्रागवत् नाम तत्पुरुषसमासः भवति, समस्यते इति भावः। आवश्यकत्वे गम्यमाने इति भावः। मासे देयं ऋणम्, मासे इति व्याख्याता कथयति सामीप्याधिकरणत्वे सप्तमी क्व मासे इत्यत्र मास कथयति अग्रे मास अव्यवहितोत्तरकाले प्रत्यर्पणीयमित्यर्थः। तत्र अग्रे मूले किमुक्तं, ऋणग्रहणं नियोगोपलक्षणार्थं। नियोगः नाम निर्धारणसूचकं। किं ऋणग्रहणम् इति। मासे देयम् इत्यस्ति खलु, अत्र
तत्पुरुषे कृतिबहुलम् इत्यनेन सूत्रेण सप्तम्याः अलुक् भवति इत्यपि अत्र अवधेयम्। सम्यक् इति भावः। समस्तपदमेव इदं मासेदेयं पृथक् नास्ति, परन्तु सप्तम्याः अलुक् अस्ति। तत्पुरुषे कृतिबहुलं, बहुलग्रहणसामर्थ्यात् क्वचित् भवति, क्वचित् च न भवति। व्याख्याता कथयति ऋणपदस्य आवश्यकोपलक्षणतायाः प्रयोजनमाह पूर्वाह्णे गेयं साम इति। पूर्वाह्णे गेयं साम एवं खलु। नाम अत्र गेयम् अस्ति, परन्तु आवश्यकतया एव गेयम् इति नास्ति। पूर्वाह्णे गेयं, परन्तु व्याख्यात्रा तु पाठः समस्तवशादेव दृष्टः वर्तते, समस्ततया पाठः कृतः वर्तते समस्तपदत्वेन। व्याख्याता कथयति तत्पुरुषे इति अलुक्, तत्पुरुषे कृति इति अलुक् यत् प्रत्यये एव कृत्यः अत्र यत् प्रत्ययः एव कृत्यः अत्र विवक्षितः, नान्ये न प्रत्ययः, यतोहि कृत्यप्रत्ययाः बहवः सन्ति खलु इति भाष्यं। तेनेह न पूर्वाह्णे दातव्या भिक्षा इति, तेन अत्र न भवति इति भावः। एवं खलु। ऋणग्रहणं नियोगोपलक्षणार्थम् इति उक्तं खलु। नाम प्रकृतसूत्रे ऋणशब्दस्य ग्रहणं नियोगस्य उपलक्षणार्थं वर्तते। नाम कालस्य निश्चिततायाः द्योतकम् इदं वर्तते, नाम निश्चयेन देयम् इति। पूर्वाह्णे गेयं सामिति मूले तु समासः न दृश्यते, मध्ये व्यवधानं दृश्यते। पूर्वाह्णे गेयम् एवं खलु। अत्र इदम् उदाहरणान्तरं वा इति द्रष्टव्यं, परन्तु व्याख्याता कथयति ऋणपदस्य आवश्यकोपलक्षणतायाः प्रयोजनमाह। आमाम्, इदमपि उदाहरणं सत्यं सत्यं। तर्हि मूले पूर्वाह्णे गेयमिति एकपदत्वेनैव स्वीकर्तव्यम् इदमपि। नाम साम पूर्वाह्णे एव गेयम्, अपराह्णे वा तदितरकाले वा न गेयम् इति भावः। आवश्यकत्वम् अस्ति अत्रापि गम्यमानम्। सम्यक् इति भावः इति अत्र उदाहरणे स्पष्टता ज्ञेया। एवं खलु। यदि तु पूर्वाह्णे साम न गेयं, नाम आवश्यकता यदि नास्ति, आवश्यकत्वं यदि गम्यमानं नास्ति, तर्हि तु समासः न, तर्हि पूर्वाह्णे गेयम् इत्येव। एवमेव गते उदाहरणे अपि मासे देयमेव इति आवश्यकं नास्ति यदि, तर्हि मासे देयम् इत्यपि शक्यम्। एवं खलु इति तदेव व्याख्याता कथयन्नस्ति। व्याख्यागतः विचारस्तु सम्पन्नः। अस्तु, एतावान् भागः, एतावान् विशेषः अस्मिन् सूत्रे भवति। सम्यक्। अग्रिमं सूत्रं पश्यामः। सूत्रं वर्तते संज्ञायाम्। व्याख्याता कथयति सप्तमी इत्यनुवर्तते। संज्ञायाम् इत्यत्र इति पदम् अपि सप्तमीविभक्तेः एकवचने एव अस्ति, ततः सप्तमी इति पदस्य अनुवर्तनम् अत्र भवति। सुप्सुपा समासः विभाषा सुप् सहसुपा सुप् समासः तत्पुरुषः विभाषात् सप्तमी इति सर्वमत्र अनुवर्तते। तदाह सप्तम्यन्तं सुपा प्राग्वतसंज्ञायाम्। मूले उक्तं खलु सप्तम्यन्तं सुपा नाम सुबन्तेन, प्राग्वत् नाम पूर्वतसमासं प्राप्नोति, तत्पुरुषश्च समासः भवति संज्ञायां गम्यमानायाम्। वाक्येन संज्ञा अनवगमात् नित्यसमासोऽयम् इति मूले उक्तं। नाम वाक्येन तु संज्ञा न गम्यते खलु, संज्ञा कस्यापि वाक्यात्मिका न भवति, एकपदात्मिकैव भवति, अतः अयं समासः नित्यसमासः भवति इति। अरण्ये तिलकाः। व्याख्याता कथयति अरण्ये तिलकाः इति वने कशेरुकाः इति च संज्ञाशब्दौ वने कशेरुकाः इत्यपि अस्ति खलु। एवं खलु। तत्र
अरण्ये ये तिलविशेषाः भवन्ति तेषां संज्ञा अस्ति। अरण्ये तिलकाः, हलदन्तात् सप्तम्याः संज्ञायाम् इत्यनेन सप्तम्याः अलुक् भवति अत्र। वने कशेरुकाः, कसेरु इति उच्यते। इदमपि तत्र वनस्पतिविशेषः एव भवति अयमपि। संज्ञा अस्ति परन्तु सप्तम्याः व्याख्याता अपि कथयन् अस्ति हलदन्ताः सप्तम्याः संज्ञायाम् इति अलुकु इति। मूले तु उक्तमेव अस्ति हलदन्ताः, यतोहि अग्रे पठिष्यते, अतः मूलकारः अपि तत्सूत्रम् आवश्यकतानुरोधेन कथयन् अस्ति। हलदन्तात् सप्तम्याः संज्ञायां, संज्ञा च अत्र गम्यमाना अस्ति एवं खलु इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रे सूत्रं भवति, अग्रिमं सूत्रं पठनीयमस्ति अधुना। तेन अहोरात्रावयवाः इति। तेन इति तृतीयाविभक्तेः एकवचनान्तं भवति। अहोरात्रावयवाः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। अहञ्च रात्रिश्च अहोरात्रं तस्य अवयवाः अहोरात्रावयवाः एवं खलु। समाहारद्वन्द्वगर्भषष्ठी तत्पुरुषसमासः अस्मिन् पदे भवति। व्याख्याता अपि कथयति अहोरात्रयोः अवयवाः इति विग्रहः एतेन इतरेतरयोगद्वन्द्वतया उच्यमानम् अस्ति। किम् अहोरात्रयोः इति। अत्रापि तदेव, नाम सुवामन्त्रिपराङ्वत्सरे इत्यतः सुपा प्राक्डारात् समासः इत्यतः समासः। अपि च व्याख्याता कथयति विभाषा इत्यपि, अपि च व्याख्याता कथयति सप्तमी इत्यनुवर्तते, सप्तमी इत्यस्य अनुवर्तनं भवति। गतसूत्रे विभाषा इति न सम्बध्यते संज्ञायां, यदि मया उक्तं तर्हि तत् परिष्करणीयम् एवं खलु। यतोहि संज्ञा तु नित्यसमासत्वेनैव गम्यते इति भावः। अस्तु, अग्रे कथयति व्याख्याता तेन इति तदन्तग्रहणम्। भोः तेन इत्यनेन तु तदन्तस्य ग्रहणं कर्तव्यम् इति भावः। नाम तत्प्रत्ययः अस्ति, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, तावदेव। एवं किल। तदाह अह्नो रात्रेश्चावयवाः इति मूले सूत्रार्थः द्रष्टव्यः। अह्नः रात्रेः च अवयवाः ये भवन्ति, अपि च सप्तम्यन्ताः ते भवेयुः। सप्तम्यन्ताः क्तान्तेन सह प्रागुत, नाम क्तान्तेन सह समस्यन्ते तत्पुरुषसमासश्च सः भवति इति भावः। व्याख्याता कथयति अहरवयवस्योदाहरति, नाम अह्नः अवयवस्य उदाहरति। किं पूर्वाह्णकृतम् इति। तर्हि कथं विग्रहः? पूर्वाह्णे कृतं पूर्वाह्णकृतं, सम्यक्। प्रातिपदिकसंज्ञा समासः प्रातिपदिकसंज्ञा सुबलुक्, ततः पूर्वाह्णकृतमिति रूपं सिद्धं भवति। रात्र्यवयवस्योदाहरति, अपररात्रकृतं। कथं विग्रहः चेत् अपररात्रे कृतम् अपररात्रकृतं, सप्तम्यन्तस्य क्तान्तेन समासः भवति। एवं खलु। अवयवग्रहणं किम् अह्नीदृष्टम् एवं खलु। अपररात्रं तत्र अह्नः अवयवः भवति, पूर्वाह्णमपि अह्नः अवयवः भवति। अतएव उक्तं खलु अह्नः रात्रेश्च अवयवाः सप्तम्यन्ताः। पूर्वाह्णे इति अवयव नाम समग्रः अह्नः अवयववाचकशब्दः वर्तते। एवं खलु। अपररात्रि इति शब्दोपि
समग्रायाः रात्रेः अवयववाचकशब्दः वर्तते, सप्तम्यन्तश्च वर्तते, तस्य च समासः भवति। सम्यक्। अग्रे सूत्रं नाम अतः तत्र अह्नि दृष्टम् इत्यत्र अवयववाचकत्वं नास्ति अह्नशब्दस्य, अहन् शब्दस्य। अतः अत्र अयं समासोऽपि न भवति, अन्यथा अहर्दृष्टम् इति किमपि अनिष्टं रूपं लभ्यते स्म, तन्मा भूत्। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं वर्तते तत्र, तावदेव। तत्र इति अव्ययं भवति, एवं खलु। प्रकृते सुप् सह सुपा समासः तत्पुरुषः विभाषा सप्तमी तेन रात्रावयवः तेनाहोरात्रावयवाः इत्यतः तेन इत्यपि अनुवर्तते। व्याख्याता कथयति तत्र इति शब्दस्वरूपग्रहणं, नाम त उ त ऋ अ इति वर्णानुपूर्वी निर्मितः तत्र इति शब्दः अत्र ग्राह्यः, अव्ययरूपश्च, अव्ययत्वं तस्य भवति। कथयति सप्तमी इति तेन इति चानुवर्तते। अस्तु, तदाह तत्रेत्येतत् सप्तम्यन्तं तेन सह प्राग्वदिति मूले उक्तं खलु। तत्र इति सप्तम्यन्तं, सप्तमी तत्र भवति परन्तु तस्य लुक् भवति। तत्र इत्येतत् सप्तम्यन्तं क्तान्तेन सह प्राग्वत्, नाम क्तान्तेन पदेन सह समस्यते, पूर्वत तत्पुरुषसमासः भवति इति भावः। तत्र भुक्तम् इत्यस्ति। किमर्थं समासः अयं कथयति समासस्वरः प्रयोजनं समासस्य इत्यनेन विधीयते, तच्च स्वरप्रकरणे ज्ञास्यते। अग्रे कथयति तत्र भुक्तस्य इदं तात्र भुक्तम् इति च एवं खलु। तत्र भुक्तस्य इदं किं वमनम् इत्यादिकम्, एवं खलु। तात्र भुक्तं भवति, तस्येदमित्यनेन अण इति प्रत्ययः भवति, अतः तात्र भुक्तम् इत्यपि रूपं भवति इति विशेषः कश्चन उक्तः, एवं खलु। अग्रे अस्ति क्षेपे, नाम गतसूत्रे विषयः सम्पन्नः, एकमेव उदाहरणमासीत्। इदानीम् अग्रिमं सूत्रं क्षेपे इत्यस्ति। अस्मिन् सूत्रे अपि एकमेव पदमस्ति, सप्तम्यन्तं। व्याख्याता कथयति सप्तमी इति तेनेति च अनुवर्तते, अन्यच्च तदेव, नाम सुप् सह सुपा समासः तत्पुरुषः विभाषा तेन सप्तमी इत्यादिकं सर्वम् अनुवर्तते इति भावः। अग्रे कथयति तदाह सप्तम्यन्तं क्तान्तेन प्रागवत् निन्दायाम् इति, नाम सप्तम्यन्तं यदस्ति तत् क्तान्तेन सह समस्यते, पूर्वत् नाम तत्पुरुषसमासः पूर्वत् भवति, निन्दायां क्षेपः, नाम क्षेपो नाम निन्दा यदि गम्यमाना भवति तर्हि, एवं खलु। पूर्वं तु धांक्षेण क्षेपे इति आसीत्, इदं तु क्षेपे इति, तावदेव। अस्तु, तर्हि तत्र उदाहरणं द्रष्टव्यम्। अवतप्ते नकुलस्थितं त एतत्, अवतप्ते नकुलस्थितं त एतत्, एवं खलु। स्थितमिति भावेक्तः, नकुलेन स्थितं, कर्तृकरणे कृता बहुलम् इति समासः, क्व नकुलेन स्थितं नकुलस्थितं। कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति परिभाषया नकुलस्थितशब्दोऽपि कृतान्तः। कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणं, तत्र गतिपूर्वकस्य उदाहरणं पूर्वं दृष्टं, कारकपूर्वकस्य क्षेपे इत्यत्र पठिष्यति इत्युक्तमासीत् खलु। अतः कारकपूर्वस्य उदाहरणमिदं भवति। कथयति नकुलस्थितशब्दोऽपि क्तान्तः एव, सम्यक्।
तेन सः अवतप्ते नाम ऊष्णे इति सप्तम्यन्तस्य अनेन समासे कृते अनेन केन अनेन सूत्रेण समासे कृते अवतप्ते नकुलस्थितम् एवं खलु तप्तभूमौ यथा नकुलः अस्थिरः सन् इतस्ततः धावति एवं खलु तद्वत् भवतः अपि इदं कार्यं कर्म वा अवतप्ते नकुलस्थितम् अस्ति इति भावः एवं खलु ततः कथयति तदेव व्याख्यात उदाहरणस्य स्वारस्यमपि कथयन्नस्ति विवरणं यच्छन्नस्ति किं हे देवदत्ता ते तव मूले उक्तं खलु मूले उदाहरणम् अवधानेन दृष्टं खलु अवतप्ते नकुलस्थितं त एतत् नाम ते एतत् ते नाम तव एतत् तव एतद् अवस्थानं नाम स्थितिः अवतप्ते नकुलस्थितमित्यन्वयः यथा अवतप्तप्रदेशे नकुलाः न चिरं तिष्ठन्ति तथा कार्याणि उपक्रम्य तान् निर्वर्त्य इतस्ततः धावनमित्यर्थः नाम कार्याणि उपक्रम्य नाम आरभ्य कार्याणाम् आरम्भं कृत्वा पुनः इतस्ततः धावनं करोषि हे देवदत्ता त्वम् इति अव्यवस्थितः असि इति निन्दा ज्ञेया नाम अव्यवस्थितोऽसि किमपि स्थिरतया सम्यक्तया न च करोषि इति अतः सर्वं तव अवतप्ते नकुलस्थितम् अस्ति अतः निन्दा अत्र अस्ति निन्दा अत्र गम्यते इति भावः सम्यक् ततः अग्रिमम् अस्मिन् सूत्रे एतावानेव विशेषः भवति अग्रिमं सूत्रम् अधुना वयं पश्यामः तत्र अग्रिमं सूत्रं पठामः व्याख्याता अपि कथयति मूले अपि अस्ति पात्रे समितादयश्च इति पात्रे समितादयः इति सप्तमीविभक्तेः क्षन्तव्यः प्रथमाविभक्तेः एकवचनं भवति च इति अव्ययपदं भवति प्रकृते तत्र सः सुपासमासः तत्पुरुषः क्षेपे निन्दा इत्यपि अवगम्यते इत्यपि अनुवर्तते सप्तमी षौण्डैः इत्यतः सप्तमी इति च अनुवर्तते सम्यक् ततः सूत्रार्थः द्रष्टव्यः व्याख्याता कथयति निपात्यन्ते इति मूले उक्तम् एते निपात्यन्ते क्षेपे नाम निन्दायां गम्यमानायाम् एते निपात्यन्ते के पात्रे समितादयः शब्दाः पात्रे समित आदिः येषान्ते पात्रे समितादयः एवं विग्रहः बहुव्रीहिः भवति नाम गणः कश्चन वर्तते तेषु केचन शब्दाः वर्तन्ते निन्दायां गम्यमानायां ते शब्दाः निपात्यन्ते समस्तशब्दाः निपात्यन्ते तर्हि सः गणः सकृत् अस्माभिः पठनीयः अहं तस्य गणस्य पाठं करोमि भवन्तः सकृत् तत्र यदि भवतां सविधे गणपाठः अस्ति तर्हि सः दृश्यताम् अथवा तत्र दृष्टिः क्रियताम् पात्रे समिताः पात्रे बहुलाः उदम्बरमशकः उदम्बरकृमिः कूपकच्छपः अवटकच्छपः कूपमण्डूकः कुम्भमण्डूकः उदपानमण्डूकः नगरकाकः नगरवायसः मातृपुरुषः पिण्डीशूरः पितरिशूरः गेहेशूरः गेहे नर्दी गेहे क्ष्वेडी गेहे विजिती गेहे व्याडः गेहे मेहि गेहे दाही गेहे दृप्तः गेहे धृष्टः गर्भे तृप्तः आखनिकबकः गोष्ठे शूरः गोष्ठे विजिती गोष्ठे क्ष्वेडी गोष्ठे पटुः गोष्ठे पण्डितः गोष्ठे प्रगल्भः कर्णे टिरिटिरा कर्णे चुरुचुरा अयम् आकृतिगणः वर्तते पात्रे इति एते शब्दाः अत्र द्रष्टव्याः बहुत्र अत्र सप्तम्याः
अलुक् अपि अस्माभिः द्रक्ष्यते, द्रष्टुं शक्यते। सम्यक्। अग्रे व्याख्याता कथयति, कृतसमासादिकार्याः एते शब्दाः निर्दिश्यन्ते इत्यर्थः। पात्रे समिता इति इणगतौ सम्पूर्व समिति इति शब्दस्य सिद्धिं कथयति। इणगतौ सम्पूर्वात् गत्यर्थः कर्मकश्लिशशींस्य स्थासवसजनरुहजिरेतिभ्यश्चिति कर्तरिक्तः निपातनात् सप्तम्याः अलुक् एवं खलु इत्युक्तम्। भोजनपात्रे निहिते सति सङ्गताः इत्यर्थः। एवम् अत्र क्षेपः निन्दा जायमाना अस्ति। अपि अवधानं कुर्वन्तु, निपातनादेव सप्तम्याः अलुगपि उच्यमानः वर्तते। नाम भोजनं निर्मातव्यं चेत् कियान् श्रमः भवति। धान्यानां शाकानां पदार्थानां सङ्कलनं कर्तव्यं भवति वा न वा। ततः परं तत्र अवधानं कर्तव्यं भवति, सम्यक् भवेत् पाकः इति। एवं खलु। परन्तु एते तु तथा सन्ति धूर्ताः अथवा महान्तः, किमपि न कुर्वन्ति, परन्तु यदा पाकः सिद्धः भवति, पात्राणि स्थापितानि भवन्ति, इदानीं भोक्तुं सिद्धः स्म, तदैव आगच्छन्ति, आगत्य भुक्त्वा च गच्छन्ति, किमपि कार्येण न। निन्दा अस्ति अत्र। फलितमाः भोजनेति मूले पश्यन्तु, भोजनसमये एव सङ्गताः न तु कार्ये इत्युच्यते। गेहे शूर इति गेहे एव प्रकटितशौर्यः न तु युद्धे इत्यर्थः, सिद्धिः पूर्वत्। गेहे नर्दीति कथयति, नर्दशब्दे सुप्यजातो निनिस्ताच्छील्यति णिनिः समासे सति निपातनात् अलुक् गेहे एव गर्जति, युद्धादौ तु न प्रवर्तते इत्यर्थः। अतः गेहे शूरोऽसि, अत्रापि निन्दा अस्ति। मूले उक्तम् आकृतिगणोऽयम्, आकृतिगणः अस्ति। तर्हि सूत्रे चकारः कुतः कथयति, चकारो अवधारणार्थ इति। चकारः अवधारणार्थः वर्तते। ततश्च एते यथा गणे पठिताः तथैव भवन्ति इत्यर्थः। ततः किम् इत्यतः तेनेति मूले पश्यन्तु, तेन येषां समासान्तरे घटकतया प्रवेशो न, एवं खलु। नाम ततश्च परमाश्च, व्याख्यातारं पश्यन्तु, ततश्च परमाश्च ते पात्रे समिताश्च इत्यादौ समासो न भवति इति विशेषः। परमाः पात्रे समिताः, एते तु परमाः पात्रे समिताः वर्तन्ते। एके तु भवन्ति सामान्याः पात्रे समिताः, एके तु तादृशाः भवन्ति परमाः पात्रे समिताः। भोजनानन्तरं हस्तौ अपि न स्थालीमपि नोत्थापयन्ति, तादृशाः महान्तः सन्ति। नाम निन्दा अस्ति अत्र सर्वात्मनः। एवं खलु इति कश्चन विशेषः अस्मिन् सूत्रे भवति। अन्यानि अपि उदाहरणानि, नाम गणपाठे अत्र यानि पदानि पठितानि तेषां पदानां यथा यथं प्रयोगः अस्माभिः शक्यः कर्तुं सम्यक्। ततः अग्रिमं सूत्रमधुना वयं पठामः। व्याख्याता इङ्गितं करोति पूर्वकालैका। मूले पश्यामश्चेत् सूत्रं भवति पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन इति। तत्र सूत्रे पूर्वकालैकसर्वजरत्पुराणनवकेवलाः इति प्रथमं पदं, प्रथमाविभक्तेः बहुवचनान्तं भवति। समानाधिकरणेन इति तृतीयान्तं भवति, तृतीयाविभक्तेः एकवचनान्तं भवति। सम्यक् विग्रहः द्रष्टव्यः। पूर्वकालश्च एकश्च सर्वश्च जरच्च पुराणश्च नवश्च केवलश्च पूर्वकालैकसर्वजरत्पुराणनवकेवलाः, एवं खलु। इतरेतरयोगद्वन्द्वः भवति। तैः नैव प्रथमान्तमेव अस्तु।
समानाधिकरणेन इति अस्ति। तत्र किं नाम समानाधिकरण्यम् इत्येतस्मिन् विषये कथयिष्यते अग्रे। तत्र व्याख्याता कथयति सुप् इत्यनुवृत्तं नाम अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यं खलु। तदेव सुप् सः सुपा समासः तत्पुरुषः विभाषा इति सर्वम् अनुवर्तते। कथयति सुप् इति अनुवृत्तं बहुवचनेन विपरिणम्यते एवं खलु। सुप इति चानुवर्तते पूर्वः कालः यस्य सः पूर्वकालः, पूर्वकालशब्दविषये कथयन्नस्ति, पूर्वकालवृत्तिरित्यर्थः। ततश्च पूर्वकाल इत्यनेन पूर्वकालवृत्त्यर्थकशब्दस्य ग्रहणम् एवं खलु। तद् उदाहरणे स्फुटीभविष्यति। एकादिशब्दास्तु षट् स्वरूपपराः, नाम पूर्वकालशब्दः स्वरूपपरः न, अत्र पूर्वकालवृत्त्यर्थकशब्दः गृह्यते। तत् उदाहरणे इतोपि स्फुटीभविष्यति। उक्तमेव एकादिशब्दास्तु षट् ये अन्ये वर्तन्ते ते तु स्वरूपपराः एव वर्तन्ते। आहत्य सप्तभिः शब्दैः यत्र चर्चा कृता अस्ति। सम्यक्। तथा च पूर्वकालादयः सप्तसुबन्ताः समानाधिकरणेन सुबन्तेन समस्यन्ते, सः तत्पुरुषः इत्यर्थः। किं नाम समानाधिकरणं तद् कथयति। समानं नाम एकम्, अधिकरणम् अर्थात् वाच्यं यस्य इति विग्रहः इति समानाधिकरणस्य सरलतमा परिभाषा अथवा सरलतमः विग्रहः अत्र उक्तः वर्तते। इतोपि कथयति एकार्थवृत्तित्वं नाम एकस्य कस्यचित् अर्थस्य उभाभ्यामपि बोधः जायमानः स्यात् पूर्वोत्तरपदाभ्याम्। एकार्थवृत्तित्वं समानाधिकरण्यमिति फलितम्। एकार्थेव वर्तनम् उभयोः स्यात् पदयोः, यत्र तत्र समानाधिकरण्यं भवति। अतः तादृशेन समानाधिकरणेन सुबन्तेन एते समस्यन्ते ये परिगणिताः प्रथमे पदे प्रथमान्ततया। अग्रे कथयति पूर्वनिपातेति मूले उक्तं। तत्र विशेषणं विशेष्येण बहुलमिति सिद्धे पूर्वनिपातनार्थमिदं सूत्रं। विशेषणं विशेष्येण बहुलम् येषु उदाहरणेषु एकं विशेष्यपदं भवति, अपरं विशेषणपदं भवति। तर्हि विशेषणं विशेष्येण बहुलम् इत्यनेन एव खलु सिद्धिः शक्या कर्तुम् इति चेत् पूर्वनिपातनार्थम् इदं सूत्रं भवति इत्युच्यते। एवं खलु। नाम एते शब्दाः पूर्वपदत्वेनैव भवेयुः इति भावः। एवं खलु। उदाहरणानां प्रस्तुतिकरणात् पूर्वम् इतोपि केचन विशेषाः मूले अपि व्याख्यात्रापि उच्यमानाः वर्तन्ते। कथयति पश्चात् अनुलिप्तः पूर्वं स्नातः पश्चात् अनुलिप्तत्वेन विशेष्टुं शक्यते। एवं खलु। नाम यः पश्चात् अनुलिप्तः नाम चन्दनादिकं येन अनन्तरं लेपितं पूर्वं स्नातत्वेन सः पश्चात् यः अनुलिप्तः सः पूर्वं स्नातः भवति खलु। पूर्वं स्नातः पश्चात् अनुलिप्तः, यः पूर्वं स्नातः भवति सः पश्चात् अनुलिप्तोऽपि भवति, अतः विशेष्टुं शक्यते। अतः विशेषणं विशेषेण इति समासे सति अन्यतरस्य पूर्वनिपातः अन्यतरस्य उभयोः अपि पूर्वनिपातः स्यात्। पूर्वनिपाते पूर्वकालवृत्तिशब्दस्यैव पूर्वनिपातार्थमिदं वचनं किं पूर्वकाल इति। एवमेव एकादीनामपि इत्यर्थः। एकशब्दविषये प्रयोजनान्तरमप्याह एकशब्दस्येति मूले पश्यन्तु। एकशब्दस्य दिक्सङ्ख्ये संज्ञायाम् इति नियमबाधनार्थञ्च संज्ञायां गम्यमानायामेव समासः भवति। अतः सः नियमः एकशब्दसन्दर्भे न प्रवर्तते। तच्च सूत्रमग्रे पठिष्यते। एवं खलु। व्याख्याता कथयति दिक्सङ्ख्ये संज्ञायां समस्येते इति नियमस्य वक्ष्यमाणतया एकनाथि इत्यत्र विशेषणसमासस्य बाधे प्राप्ते
तत्प्रतिप्रसवार्थम् अपि एकग्रहणम् इत्यर्थः। नाम तस्य अपवादत्वेनापि एकग्रहणं सूत्रे कृतं वर्तते। एकशब्दस्य पूर्वनिपातः इति तु अस्ति एव। इति नियमार्थं च इति उक्तमेव मूले। इति नियमबाधनार्थं दिक्सङ्ख्येतुन्यायाम् इत्यस्य नियमस्य बाधो भवतु तदर्थमिदं सूत्रम् इति भावः। सम्यक्। इदानीं तत्र उदाहरणानि द्रष्टव्यानि। कथयति स्नातानुलिप्त इति। पूर्वं स्नातः पश्चात् अनुलिप्तः स्नातानुलिप्तः। कथयति विग्रहवाक्यवद इह पूर्वपश्चात् शब्दाभावे अपि स्नानानुलेपनयोः पौर्वापर्यं समासगम्यमेव। एवं खलु। पूर्वकालः समस्यते इत्युक्ते परकालेन इत्यर्थात् प्रतीतेः। एवं खलु। पूर्वकाले स्नानं जातमस्ति, अतः एषः स्नातः अस्ति। अनन्तरकाले अनुलेपनं जातमस्ति, अतः एषः अनुलिप्तः वर्तते। अतः पूर्वकालवाचकः यः शब्दः तेन सह तत्र समानाधिकरणं पदं समस्यते। तच्च समानाधिकरणं किं वर्तते? अनुलिप्तः इति। इदानीम् अत्र समानाधिकरणं तु अनुलिप्तः इत्यपि अस्ति। नाम उभयमिदं विशेषणमेव वर्तते। कश्चन देवदत्तः इति चेत् उभयोः पूर्वनिपातः स्यात्। तन्मा भूत् इत्येतदर्थं पूर्वकालशब्दस्य सूत्रे ग्रहणं कृतं। पूर्वकालवाचकः यः शब्दः स्नातः तस्य एव अत्र पूर्वनिपातः भवति। अतः स्नातानुलिप्तः इति उदाहरणं तत्र भवति। न तु अनुलिप्तस्नातः। अन्यथा अनुलिप्तस्नातः इति अनिष्टः प्रयोगः स्यादिति भावः। एवं खलु। इति अत्रत्यः कश्चन विशेषः। अग्रिमम् उदाहरणं कथयति एकनाथ इति। एकश्चासौ नाथश्च इति विग्रहः। सरलः अस्ति विषयः। पूर्वकालैक इत्यादिना समासः भवति। पूर्वकालैक सर्वशब्दः अस्ति खलु विग्रहे। सर्वयाज्ञिकाः कथयति यज्ञम् अधीयते विदन्ति वा याज्ञिकाः क्रतूक्था सूत्रान्ता ठक् तद्धितेषु पठिष्यते सूत्रम्। यज्ञशब्दात् ठक् प्रत्यये सति याज्ञिक इति शब्दः सिद्धः भवति। सर्वे च ते याज्ञिकाश्च इति विग्रहः। सर्वशब्दस्य एव पूर्वनिपातः भवति। पूर्वकाले जरत् शब्दः अस्ति अग्रे। तत्र उदाहरणं नैयायिकाः कथयति जरन्तश्च ते नैयायिकाश्च इति विग्रहः। न्यायम् अधीते विदन्ति वा इति नैयायिकाः पूर्ववत् ठक् केन क्रतूक्था सूत्रान्ता ठक्। नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्याम् ऐचिति ऐजागमः वृद्धिनिषेधश्च तत्सर्वम् अग्रे तद्धितेषु पठिष्यते। अग्रे जीर्यते रत्रन् इति भूते अत्रन् जृधातोः जृवयोहानो इति धातोः भूते अत्रन् प्रत्ययः भवति। क्व जरन् इति शब्दे इति भावः। जीर्णनैयायिकाः इत्यर्थः। नाम समग्रं जीवनमेव जातं न्याये श्रमं कुर्वताम् अथवा न्याये पठतां पाठयतां च जीर्णाः जाताः तथा एतेषां महान् अनुभवः वा अथवा किमपि वा। अतः एते जरन्नैयायिकाः सन्ति इति भावः। पुराणशब्दः अस्ति अग्रे सूत्रे। पुराणमीमांसकाः मीमांसाम् अधीयते मीमांसकाः क्रमादिभ्यो गुन् इति मुनि सति मीमांसकशब्दसिद्धः भवति। पुराणाश्च ते मीमांसकाश्च इति विग्रहः। सम्यक्। पुराण नवशब्दः अस्ति खलु अग्रे मूले उदाहरणं दत्तं नवपाठकाः इति। नवाश्च ते पाठकाश्च इति विग्रहः अग्रे कथयति।
अत्र पुराणसाहचर्यात् नवशब्दः नूतनवाचि एव गृह्यते इति। एवं खलु। पुराणसाहचर्यात् नवशब्दः यः भवति सः नूतनवाचि एव भवति। एवं खलु। संख्यावाचकस्तु न तु संख्याविशेषवाची इति भावः। अन्तिमः शब्दः वर्तते सूत्रे केवलशब्दः, केवलवैयाकरणः। व्याकरणम् अधीयते विदन्ति वा वैयाकरणाः, तदधीते तद्वेद इति अग्रे पठिष्यते तद्धितेषु। कथयति नैवाभ्यां पदान्ताभ्याम् इति वृद्धिनिषेधः ऐजागमश्च इदमपि अग्रे पठिष्यते। केवलाश्चते वैयाकरणाश्चते विग्रहः। सम्यक् इति पूर्णगुण इत्यादि सूत्रगतः विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। सूत्रमस्ति दिक्सङ्ख्ये समुज्ञायां। दिक्सङ्ख्ये इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवत् द्विवचनान्तं भवति। समुज्ञायामिति सप्तम्यन्तं भवति। दिक् च संख्या च दिक्सङ्ख्ये इतरेतरयोगद्वन्द्वसमासः भवति। प्रकृते सुप् सः सुपा समासः तत्पुरुषः इत्यादिकं सर्वं न वर्तते। व्याख्याता कथयति अधिकार इति। अधिकार इति को उक्तम्? समानाधिकरणेन इति आपादपरिसमाप्तेरधिकारः। एवं पूर्वकालिकसर्वजलपुराणनवकेवलः समानाधिकरणेन। सम्यक्। नाम इतः आरभ्य द्वितीयाध्यायस्य प्रथमस्य अस्य पादस्य समाप्तिं यावत् अयम् अधिकारः अन्तर्भवति इति भावः। सम्यक्। कथयति पूर्वकालैक इति सूत्रस्थं समानाधिकरणेन इत्येतत् आपादसमाप्तेः अनुवर्तते इत्यर्थः। ततश्च दिक्सङ्ख्ये समानाधिकरणेन सुबन्तेन समस्येते। एवं खलु। दिग्वाचकशब्दः संख्यावाचकश्च शब्दः समानाधिकरणेन सुबन्तेन सह समस्यते, सः तत्पुरुषः इत्यर्थः। एवं खलु। ततः अग्रे कथयति ननु विशेषणं विशेषेण बहुलम् इत्येव सिद्धे किमर्थमिदं वचनम् इत्यत आह। तेनैव खलु समासः भवितुमर्हति। इदं सूत्रं कुतः अपेक्षितं? समुज्ञायामेवेति मूलयुक्तं। समुज्ञायाम् एव इति नियमार्थं सूत्रं। नाम अनयोः उभयविधशब्दयोः समुज्ञायां गम्यमानायामेव समासः भवति, नान्यथा इति नियमार्थम् इदं सूत्रं वर्तते। कथयति न चैवं सति पञ्चगावः यस्य सः पञ्चगुः इति बहुव्रीहिर्न स्यात्। पञ्च इत्यत्र संख्या अस्ति खलु। उदाहरणानि पश्चात् वक्ष्यति, ततः पूर्वं केचन विशेषाः अत्र उच्यमानाः सन्ति। न चैवं सति पञ्चगावः यस्य सः पञ्चगुः इति बहुव्रीहिर्न स्यात्। पञ्चानां गवां समाहारः पञ्चगवम् इत्यत्र तद्धितार्थोत्तरपदसमाहारे च इति समासश्च न स्यादिति वाच्यं। विशेषणं विशेषेण बहुलम् इति यदि दिक्सङ्ख्ययोः समासः स्यात् तर्हि संज्ञायामेवेति नियमशरीराभ्युपगमात्। एवं खलु। संज्ञायामेव गम्यमानायां समासः भवति इति भावः। पूर्वसूत्रं पूर्वमासः पूर्वसमुद्र इत्यत्र तु संज्ञात्वाभावे अपि कालदेशवाचकत्वात् समासः भवत्येव। ननु त्रिलोकनाथः पितृसद्मगोचरः इत्यत्र कथं कालिदासप्रयोगः? त्रिलोकशब्दस्य असंज्ञत्वात्। अत्रापि त्रिशब्दः संख्यावाचकः लोक इत्यनेन सह समस्यमानः अस्ति खलु। त्रयाणां लोकानां समाहारः इति विग्रहे तद्धितार्थोत्तरपदसमाहारे द्विगुसमासे तु द्विगोः इति ङीप्रसङ्गः त्रिलोकी इति स्यात् इति भावः। एवं खलु। अग्रे कथयति अकारान्तोत्तरपदो द्विगुः स्त्रियाम् इति स्त्रीलिङ्गत्वात् पात्रादित्वात् न स्त्रीत्वम् अभ्युपगमे यदि त्रिलोकी गणना परा स्यात् इत्यादि प्रयोगाः न युज्येरन् इति चेत् सत्यम्। उभयथा भवता सत्यमेव उक्तं। कथयति लोकशब्दः अत्र लोकसमुदायपरः। क्व त्रिलोक इति शब्दे त्र्यवयवो लोकस्त्रिलोकः इति मध्यमपदलोपि समासः अपि आश्रयितुं शक्यते कालिदासप्रयोगे।
एतच्च द्विगोर्लुगुणपत्येति भाष्ये स्पष्टं क्व कालिदासप्रयोगविषयेन, परन्तु त्र्यवयवः लोकस्त्रिलोकः इत्यत्र अत्र अत्र समुदायपरः भवति इति भाष्ये स्पष्टम् अस्ति। अपि च मध्यमपदलोपी पन्थाः भाष्ये आश्रितः दृश्यते। कालिदासचर्चा नास्ति तत्र, एवं भ्रमः न कर्तव्यः अत्र यत् कालिदासविषये भाष्यकारः कथयति न, परन्तु तादृशः प्रयोगः अन्यत्रापि अस्ति, तद्विषये अत्र चर्चा भाष्ये अस्ति इति भावः। अग्रे कथयति षोडशपदार्थानाम् इत्यत्र तु षोडशसङ्ख्याकाः पदार्थाः इति मध्यमकोद्दलोपि समासः इति अलम् इति केचन प्रयोगाः शिष्टाः अत्र चर्चाव्याजेन साधिताः। सम्यक् अस्य सूत्रस्य उदाहरणानि अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासेषु तत्पुरुषसमासप्रकरणस्यास्य अस्माकं क्रमे अष्टमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भरद्भ्यः।